ॐ शारदा गुरुभ्यो नमः अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा ॐ श्रीमहादेव नमः अथ अष्टादशदशकं रामकथा रामाभिदो रामाभिदोपोद्भरतोदजादः ज्येष्ठानुवर्ती खलु लक्ष्मणाश्च शत्रुघ्ननामाभि जगद्धिदात्रीं विमातृवाक्योञ्चितराज्य भोगो रामा सससीता सह लक्ष्मणाश्च चरञ्जडावल्कलवानरण्ये गोदावरीतीरमवापदेवीं तं वञ्जयन् रावणैज जहारसीतां यदि रूपीं रामस्य पत्नी बिहादुरस्य श्रुत्वा विलाभं वनमप्यरोदीत् श्रीनारदोभ्येत्य जगादरामं, किम् किं रोदिषि प्राकृतमर्त्यतुल्यः त्वं रावणं हन्तुमिहावीर्णो हरिकथं विस्मरसीदमार्या कृते युगे वेदवरीरिकन्या हरिं हरिम् परिमाप्तुमै च सा पुष्करद्युपगता एकाकिनी तीव्रतपश्चकारः क्षुधातया भूतशरीरिवाक्ते हरिपदे भाविनि जन्मनि स्याद् निशम्यतृष्टमनास्तदैवा कृत्वा तपस्तत्र निनायकालं तां साज स्तवनेन देवीम् प्रसाद्यकोपारुणलोचनाभ्यां निरीक्षितं निश्चरमाददाना शशापदं च त्वमरे तद्मदर्थे सबान्धवो राक्षसनं शीतिं स्वं कौणवस्पृष्टमशुद्धदेहं योगेन सद्यो विजहौ सदीसाः जादा पुनः सा मिथिलेशकन्या काले हरिं त्वां परिमापदैवाद् सहन्यतां सत्वरमाचरेन्द्रः तन्नाशकालस्तु समागतश्चा तदर्थमाराधयलोकनाथां नवाहयज्ञेन कृतोपवासः प्रसार्यतामेव सुरानराश्च कामाण्डभन्दे शुभमेव ते स्यात् इत्यूचिवांसं मुनिमेव आचार्यमागल्प्य आचार्यमाकल्प्य सलक्ष्मणस्त्वां सम्पूज्य सुस्मेरमुखिं सिंहादिरूढां च पुरोदर्शः भक्त्यानदं दं द्रुतमाप्तराम मदाज्ञयैव जातो नरत्वेन दशास्य हत्यी ददामि तच्छक्तिमहं तमेव श्रुत्वा तोक्तिं स हनूमदाद्येः साकं कवीन्द्रि कृदसेदुबन्धः लङ्गां प्रविष्टो हतरावणाद्यः पुरीमयोध्यामागमत्ससीतः ಕ್ತಿ ನ ಹಿ ಮೇ ಗುರುಶ್ಚ ನೈವಸ್ತು ಗ್ರಹಣೀ ಪಡುತ ಸತ್ಸಂಗತಿ ಪತ ಕೃಪಾಕ್ಷ ಮೈರೇ ನಮೋಸ್ತೋ ಇರಗ ಅಷ್ಟಾಶದಶಕ ಓಂ ಶ್ರೀಮಹಾದೇವ ನಮೋ ನಮಃ